श्रीविघ्नेश्वर अष्टोत्तरशतनामस्तोत्र विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः अव्ययो पूतो दक्षाध्यक्षो द्विजप्रियः अग्निगर्भचिद् इन्द्र श्रीप्रदो वाणीबलप्रदः सर्वसिद्धिप्रदर्श्यर्वा तनयः शार्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवाने कार्चित शिवः शुद्धो बुद्धिप्रियशान्तो ब्रह्मचारी गजाननः त्वयि मात्रयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुचतुरश्शक्तिसंयुतः लम्बोदरशूर्पकर्णो हरिब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशदरश्चण्डो गुणातीतो निरञ्जनः अकल्मष स्वयंसिद्ध सिद्धार्चितपदाम्बुजः सिध्धा, बीजपूरफलासक्तो वरद शाश्वतः कृतिः विद्वत्प्रियो वीतभयो गदीचक्रीक्षुचापधृत् ಕಲಿ ಶ್ರೀಜೋಜೋತ್ಫಲಕರೀಪತಿಸ್ತುತಿಹರ್ಷಿ ಕುಲಾದ್ರಿಭೇಲಲ್ಮನಾಶಂದ್ರಚೂಡಾಮಿ ಕಾಂತ ಸೌಮ್ಯೋ भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदा सच्चिदानन्दविग्रह दयायुतो दान्तो ब्रह्म द्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो यज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियवरा स्थूलतुण्डोऽग्रणीधीरो वागीशसिद्धिदायकः

तुष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं भुवम् तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तु मुत्यतः यः पूजये धनेनैव भक्त्या सिद्धिविनायकम् ದೂರ್ವಾ ದಲೈರ್ ಬಿಲ್ವತ್ರೈರ್ ಪುಷ್ಟೈರ್ವಾ ಚಂದನಾಕ್ಷತೈ ಸರ್ವಾನ್ ಕಾಮಾನ ಮಾಪ್ನೋತಿ ಸರ್ವೀನೈ ಪ್ರಮುಚ್ಯತೆ ಇತಿ ವಿಘ್ನೆಶ್ವರ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ಧನ್ಯವಾದಗಳು